श्रीमद्वाग्भट विरचितम् अष्टाङ्गहृदयं स्तोत्रस्थानं रोगानुत्पादनीयम् अध्यायम्। श्लोकः। यतेता च यथा कालं मलानां शोधनं प्रति अत्यर्थसञ्चितस्ते हि क्रुद्धः सुजीवितचिदः। समासः। यथा कालम् अनातिक्रम्य जीविताचिदः जीवितं चिन्ति इति। अत्यार्थं संचिताः संधि स्युः प्लस जीविताचिदः विसर्ग संधि। यथा कालं प्लस मलानां अनुस्वर संधि। मलानां प्लस शोधनम अनुस्वर संधि। शोधनम प्लस प्रति अनुस्वर संधि। अत्यार्थ संचिताः प्लस ते विसर्ग संधि। अंतर्लिंग विभक्ति वचनानि। यथा कालं नपुंसकलिंगम अकारांत प्रथम विभक्ति एकवचनम। मलानां नपुंसकलिंगम अकारांत षष्ठी विभक्ति बहुवचनम। शोधानां अकारांत नपुंसकलिंग प्रथम विभक्ति एकवचनम। क्रुधः अकारांत पुल्लिंग प्रथम विभक्ति बहुवचनम। विशेषाण विशेष। क्रुधः विशेषाण दोषः विशेष प्रत्यय। क्रुद्धाः कृद् धातु प्लस युक्त प्रत्यय। पदार्थ यतेता should put effects he as. जीविताचितः that which cuts breaks. शोधना eliminate. मलानां दोषास्. अत्यार्थ संचिताः exclusively accumulated. क्रुधः is angry which moves away from its seat. यथा कालं correct time, in time. अन्वय यथा कालं मलानां शोधनं प्रति यतेत च हि अत्यार्थ संचिताः ते क्रुधः जीविताचिदः स्युः. अर्थ one should always be vigilant to eliminate seasonally vitiated doshas in time itself, because if neglected they will be aggravate and may even take life. धन्यवाद.